ओम भद्रं कर्णेष्वाम देवः भद्रं पक्षेमक्षरसर्गे सुस्तमागस्तुनाभिः पैसा इधर ओम सत्योजातं प्रपद्यामि सत्योजाताय वै नमो नमः भवे भवे नाति भवे भवस्मान् भवस्वाय नमः वामदेवाय नमः ज्येष्ठाय नमः श्रेष्ठाय नमः रुद्राय नमः कालाय नमः कलविकरणाय नमः बलविकरणाय नमः बलाय नमः बलवरदनाय नमः सर्वभूतनाय नमः मनन्दनाय नमः अकडे कृष्ण वामागौरेभ्यः गौरेभ्यः गौरगौरतरेभ्यः सर्वेभ्यः सर्वसर्वेभ्यः नमस्ते रुद्रोभ्यः ओम वामदेवाय नमः ज्येष्ठाय नमः श्रेष्ठाय नमः रुद्राय नमः